शुक्लाम्भरधरम् विष्णुम् शिशिवर्णम् चितुर्भुजम् प्रसन्नवदनम् ध्याये सर्वविघ्नोपशान्तये यस्य द्विरदव्र्याध्यापारिष्यद्यः परः सतम् विघ्नम् निघ्नन्ति सततं विश्वक्सेनम् तमाश्रये व्यासं वसिष्ठनक्तारम् सिद्धे पौत्रमकल्मषम् परासरात्मजं वन्दे सुखतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनि देवाशिष्टाय नमो नमः अविकाराय सुध्याय निध्याय परमात्मने सदेकरूपरूपाय विष्णवे सर्वजिष्णवे य स्मरण जन्म संसारबंदरा विमुचत नमस्म विष्ण प्रभ विष्णवे ओं नमो विष्ण प्रभ विष्णवे श्रीवैसाएन उचा श्रोता धर्मशेषेना पावना चर्व युतिषिर साम पुनरेवाभ्यषता युधिष्ठिरौ वाचा किमेकम् दैवतं, लोके किं व्यापेकम् पारायणम् स्तुवन्तः कं कमर्षन्तः प्राप्नयोर्मानवः शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किञ्च संसार चिन्तुर्जन्मसंसारबन्धनात् श्रीभीष्म उवाचा जगत्प्रभुं देवदेवं मनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोदितः तमेव नित्यं भक्त्या पुरुषमव्ययम् निहायन् स्तुव नमः चायजमानस्तमेव च अनाधिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुव नित्यं भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनादं महद्भूतं सर्वभूतमहोद्भवम् एष मे सर्वधर्माणं धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरे काक्षं स्तवेच्यन्दरः सदा परमं यो महातेजः परमं यो महातपः परमं यो महद्ब्रह्म परमं यः पारायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यव्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलम्यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम्न सहस्रम् मे श्रुपापभयापहम् यानि नामानि गुणानि विख्यातानि महात्मनभा ऋषिविपरि गीतानि तानि वक्ष्यामि भूतये ऋषीर्नाम्नम् सहस्रस्य वेदव्यासो महामुनिः चन्दो नुष्टप्तदा देवो भगवान् देवकीसुतः अमृतां सुद्भवो बीजं सिक्तिर्देवकीनन्दनः त्रिसा माहृदयम् तस्य शान्ता देवी नियुज्यते विष्णुम् जिष्णुं महाविष्णुम् प्रभविष्णुम् महेश्वरम् अनेकरूपद नमामि पुरुषोत्तमम् अस्य श्री विष्णु दिव्य शास्त्र नाम स्त्रोत्र महामंत्र श्री वेद विहासो भगवान ऋषि अनुष्टु चंद श्री महाविष्णु परमात्मा श्री वनारायण देवता अमृता सुद्भव भानुरी बीज देवकी नंदन सृष्टि शक्ति उद्भव शोभना देव इत पर इति परमो मंत्र शङ्खवृन्नन्दकी चिक्रीति कीलकं साङ्कन्वगदाधर इत्यस्त्रं हृदाङ्गपाणि रक्षभ्य इति नेत्रम् त्रिसामासामगसामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतु सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्ध्य सहस्रनाम जपे पारायणे विनियोगः <laughs> फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिविरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनियादरि नलिनगदाशङ्कपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वेदसुरनिरश्चन्द्रसूर्योचनेत्रे कण्णावासशिरोधैर्मुखमपि दहनो यस्य वास्तैमब्धिः अन्तस्तं यस्य विस्वं सुरनरखगो भोगि गन्धर्वदयितैः चित्रं रं रम्यते तं त्रिभुवनविष्णुमीसां नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगसयनं पद्मनाभं सुरेशम् विस्वाधारं गगनसदृश्यं मेघवर्णं सुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगि हृदयानगम्यं वन्दे विष्णुम्बाभयहरं सर्वलोकैकनादं मेघश्यामं पीतकौशय्यवासं श्रीवत्साङ्गं कौस्तभोद्भसिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनादम्